ओम श्री गुरुभ्यो नमः। हरि ओम। त्रिवत्स्तोमो भवति ब्रह्मवर्चसं वै त्रिवृत् ब्रह्मवर्चसमेवावरुन्धे अग्निष्टोमः सोमो भवति ब्रह्मवर्चसं वा अग्निष्टोमः ब्रह्मवर्चसमेवावरुन्धे रथन्तरगुं साम भवति ब्रह्मवर्चसं वै रथन्तरं ब्रह्मवर्चसमेवावरुन्धे परिस्रजी होता भवति अर्णोमिर्मिरस्त्रिशुक्रः एतद्वै ब्रह्मवर्चसस्य रूपं रूपेणैव ब्रह्मवर्चसमवरुन्धे बृहस्पतिरगामयत देवानां पुरोधां गच्छेयमिति स एतं बृहस्पतिसवमपश्यत् तमाहरत् तेनायजत ततो वै स देवानां पुरोधामगच्छत् यः पुरोधागामः स्यात् स बृहस्पतिसवेन यजेत पुरोधामेव गच्छति तस्य प्रातः सवने सन्नेषु नाराशपुंसेषु एकादश दक्षिणानीयन्ते एकादश माध्यन्दिने सवने सन्नेषु नाराशपुंसेषु एकादश तृतीय सवने सन्नेषु नाराशपुंसेषु त्रयस्त्रिगुंशत् सम्पद्यन्ते त्रयस्त्रिगुंशत् वै देवताः देवता एवावरुन्धे अश्वश्चतुस्त्रिगुंशः प्राजापत्यो वा अश्वः प्रजापतिश्चतुस्त्रिगुंशो देवतानां यावतीरेव देवताः ता एवावरुन्धे कृष्णाजिनेऽभिषिञ्चति ब्रह्मणो वा एतद्रूपं यत्कृष्णाजिनं ब्रह्मवर्चसेनैवैनकुं समर्धयति आज्येनाभिषिञ्चति तेजो वा आज्यं तेज एवास्मिन् दधाति। ॐ